श्रीकल्याणवृष्टिस्तवः कल्याणवृष्टिभिरिवावृतपूरिताभिः लक्ष्मीस्वयंवरणमङ्गलदीपिकाभिः सेवाभिरम्भ तव पाद सरोजमूले नाकारि किं मनसि भाग्यवतां जनानाम् एतावदेव जननी स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्य दरुणायुत सुदरस्य त्वद्विग्रहस्य परया सुदया लुतस्य ईशत्वनाम कलुष कतिवा न सन्ति ब्रह्मादय प्रतिभवं प्रलयाभिभूताः एक स एव जननी स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरितावकीनं कारुण्यकन्दलित कान्तिभरं कटाक्षं कन्दर्पकोटि सुभगास्त्वयि भक्ति भाजः सम्मोहयन्ति तरुणी भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संस्मृतौ यमघटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः हन्तु पुरामदिघलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वतमृता प्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिसरसीरुहयो प्रणामः किं च स्फुरन्मकुटमुज्ज्वलमातपत्रं त्वे चामरे च महतीं वसुधां ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम् हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकय त्रिपुरसुन्दरि मां कदाचित् नूनं मया तु सदृश करुणै
जातो जनिष्यति जनो न च जायते वा। ह्रीं ह्रीमिति प्रतिदिनं जपतां तवाक्यां किं नाम दुर्लभमिह त्रिपुराधिवासे। माला किरीटमदवारण माननीय तां सेवते वसुमती स्वयमेव लक्ष्मीः। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि। त्वद्वन्दनानि दुरितहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम्। कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य कण्ठपरशो परभैरवस्य पाशाङ्कुशैक्षव शरासन पुष्पबाण सा साक्षिणे विजयते तव मूर्तिरेका। लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुम पङ्कशोणं भास्वत्किरीटममृतांशु कलावतंसं मध्ये त्रिकोणनिलयं परमामृतार्द्रम्। ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति। त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुह सम्भवादि। ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितं स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् तस्य क्षोणि भुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मल सूक्तिभारभरिता जागर्ति दीर्घं वयः वाणी निर्मल सूक्तिभार